नमस्कारम्। एते मम संस्कृतेन यात्रस्य तृतीयभागः। संस्कृतभारते पठित्वा मम पतिः सह आवां संस्कृते एव वार्तालापं कर्तुं प्रयासं कृतवती। यदा कति कठिनवाक्यम् अथवा शब्दं जानातुम् इच्छा आसीत् तदा एतानि उपयोगं कुर्वः। प्रथमं सर्वजनाः जानितवन्तः गूगल् ट्रान्स्लेट्। परन्तु सावधानं किञ्चित् समयः उत्तमम् उत्तरं न ददाति। द्वितीय संस्कृतं भारत्याः चित्रपदकोशः। अत्र सर्वदिनं प्रयोगं कृतवन्तः अधिकशब्दानि सन्ति। उदाहरणं नेत्रं, कर्णः, समीपे, पुरतः, पृष्ठः। तृतीय शब्दकोश learnsanskrit.cc उत्तमम् अर्थम् उदाहरणं सह ददाति। अहम् एतत् मम दूरवाणे प्रथमपृष्ठः स्थापितवती। आगामि समये अहं वदिष्यामि कथं मम बालः भवान् च मम सहायं ददाति। भवान् जानाति कथं? प्रणामः।